गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत महापुराणम सप्तमः स्कन्धः अथ प्रथमो अध्यायः। श्री राजोवाच। समः प्रियः सुहृद् ब्रह्मन् भूतानां भगवान् स्वयं इन्द्रस्यार्थे कथं दैत्यान् अवधीद् विषमो यथा न ह्यस्यार्थः सुरगणैः साक्षान्निः श्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणस्य हि इति नः सुमहाभाग नारायण गुणान् प्रति संशयः सुमहान् जातस्तद्भवश्चेत्तुमर्हति। श्री शुक उवाच। साधु पृष्टं महाराज हरेश्चरितम् अद्भुतं यद् भागवत महात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथां निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृते परः स्वमाया गुणमाविश्य बाध्यबाधकतां गतः सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः न तेषां युगपद्राजन् ह्रास उल्लास एव वा जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान् तमसो यक्षरक्षांसि तत्कालानुगुणो भजत ज्योतिरादिरिवा भाति सङ्घातान्न विविच्यते विदन्त्यात्मानमात्मस्थं मथित्वा कवयोऽन्ततः यदा शिश्रक्षुः पुर आत्मनो परो रजः सृजत्यस्य पृथक् स्वमायया सत्त्वं विचित्राशु रिरंशुरीश्वरः सशिष्यमाणस्तम् ईरयत्यसौ कालं चरन्तं सृजति स आश्रयं प्रधानपुंभ्यां नरदेव सत्यकृत या एष राजन्नपि काल ईशिता सत्त्वं सुरानीकमिवैधयन्त्यतः तत्प्रत्यनीकान् सुरान् सुरप्रियो रजस्तमस्कान् प्रमृणेत्युरुश्रवाः अत्रैवोदाहृतः पूर्वम् इतिहासः सुरर्षिणा प्रीत्या महाक्रतौ राजन् पृच्छते जातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ वासुदेवे भगवती सायुज्यं चेदि भूभुजः तत्रासीनं सुरऋषिं राजा पाण्डुसुतः क्रतौ पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदं। श्री युधिष्ठिर उवाच। अहो अत्यद्भुतं ह्येतद् दुर्लभैकान्तिकनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैद्यस्य विद्विषः एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दया वेनो द्विजस्तमसि पातितः दमघोषसुतः पाप आरभ्य कलभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रश्च दुर्मतिः सप्तोरशक्रद्विष्णुं यद् ब्रह्म परमव्ययं शिवत्रो न जातो जिह्वायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवती दुर्वग्राहधामनि
पश्यतां सर्वलोकानां लयमीयतुरञ्जसा एतद् भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना ब्रूह्येतद् अद्भुततमं भगवांस्तत्र कारणम्। श्री शुक उवाच राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुष्टः प्राह तमाभाष्य शृण्वत्यास्तदसदः कथा। श्री नारद उवाच निन्दनस्तव सत्कारण्यार्थं कलेवरं प्रधानपरयो राजन् न विवेकेन कल्पितं हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा वैषम्यमिह भूतानां ममाहमिति पार्थिव यन्निबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वधः तथा न यस्य कैवल्याद् अभिमानोऽखिलात्मनः परस्य दं कर्तुर्हि हिंसा केनास्य कल्प्यते तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्ज्यात् कथञ्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मत्स्यन्तन्मयामियात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः पेशस्कृता रुद्धः कुटयायां तमनुस्मरन् संरभं भययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवति मायामनुज ईश्वरे वैरेण पूतपाप्मानस्तमापुरनुचिन्तया कामाद्द्वेषाद् भयात् स्नेहाद्यथा भक्तैश्वरे मनः आवेश्य तदघं हित्वा बहवस्तद्गतिं गताः गोप्यः कामाद् भयात् कंसो द्वेषाच्चैदाद्ययो नृपाः सम्बन्धाद् वृष्णयः स्नेहाद्धूयं भक्त्या वयं विभो कथमोऽपि न वैनः स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मात्रस्वश्रेयो वश्चैद्यो दन्तवक्त्रश्च पाण्डव पार्षदप्रवरणो विष्णोर् विप्रशापात्पदाच्युतौ। श्री युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासाभिमर्शनः अश्रद्धेय इवा भाति हरेरेकान्तिनां भवः देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्ध मे तदाख्यतुमर्हसि। श्री नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णोर्लोकं यदृच्छया सनन्दनादयो जगमुश्चरन्तो भुवनत्रयं पञ्चषड्ढायनार्भाभाः पूर्वेषामपि पूर्वजाः दिग्वाससः शिशून्मत्वा द्वास्थौ तान् प्रत्यषेधताम् अशपन् कुपिता एवं युवां वासं न चार्हतः रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्ठाम् आसुरीं योनिं बालिशौ यातमाश्वतः एवं सप्तौ स्वभवनात् पतन्तौ तैः कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पितां जज्ञाते तौ दितेः पुत्रौ दैत्यदानवबन्दितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षोऽनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोऽधरोद्धारे बिभ्रता शौकरं वपुः हिरण्यकशिपुः पुत्रं
प्रहरादं केशवप्रियं जिघांसुरकरोन्नाना यातनां मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनम् भगवत्तेजसा स्पृष्टं नाशक्नोद्धन्तुमुद्यमैः ततस्तौ राक्षसौ जातौ केशिन्यां विश्रवः श्रुतौ रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा न्यहनच्छापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियौ जातौ मातृश्वश्रात्मजौ तौ अधुना शापनिर्मुक्तौ कृष्णचक्रहतांहसौ वैरानुबन्धतीव्रेण ध्यानेनाच्युतसात्मताम् नीतौ पुनर्हरेः पार्श्वं जगमतुर्विष्णुपार्षदौ श्रीयुधिष्ठिर उवाच। विद्वेषो दैते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन्येन प्रहरादस्याच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहरादचरित्रोपक्रमे प्रथमोऽध्यायः। बोलो वृन्दावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।